एकादश स्कन्धः अथ सप्तविंशोऽध्यायः 27th chapter। उद्धव उवाच क्रियायोगं समाचक्ष्व भवदाराधनं प्रभो यस्मात् त्वां ये यथार्चन्ति सात्वताः सात्वतर्षभ एतद्वदन्ति मुनयः बहुर्निःश्रेयसं नारदो भगवान् व्यास आचार्यः अंगिरसस्तुतः निःसृतं ते मुखाम्भोजात् यदाह भगवान् अजः पुत्रेभ्यो भृगुमुख्येभ्यः देव्यै च भगवान् भवः एतद्वै सर्ववर्णानाम् आश्रमाणां च सम्मतौ श्रेयसामुत्तमं मन्ये स्त्रीशूद्राणां च मानद एतत् कमलपत्राक्ष कर्मबन्धविमोचनं भक्ताय च अनुरक्ताय ब्रूहि विश्वेश्वरेश्वर। श्रीभगवानुवाच न हि अन्तो अनन्तपारस्य कर्णकाण्डस्य च उद्धव संक्षिप्तं वर्णयिष्यामि यतावद् अनुपूर्वशः वैदिकः तान्त्रिकः मिश्र इति मे त्रिविधो मखः त्रयाणामीप्सितेनैव विधिना मां समर्चयेत् यदा स्वनिगमेन उक्तं द्विजत्वं प्राप्य पूरुषः यथा यजेत मां भक्त्या श्रद्धया तन्निबोधने अर्चायां तण्डिलेऽग्नौ वा सूर्ये वाप्सु हृदि द्विजे द्रव्येण भक्तियुक्तो अर्चेत स्वगुरुं माम् अमायया पूर्वं स्नानं प्रकुर्वीत दौतदन्तोऽङ्गशुद्धये उभयेरपि च स्नानं मन्त्रैः मृद्ग्रहणादिना सद्योपास्त्यादिकर्माणि वेदेन चोदितानि मे पूजातैः कल्पयेत् सम्यक् संकल्पः कर्म पावने शैली दारुमहीलौहि लेप्या लेख्या च सैकते मनोमयी मणिमयी प्रतिमाष्टविधा स्मृता चलातलेति द्विविधा प्रतिष्ठा जीवमन्दिरम् उद्वासा वाहनेन स्तः स्थिरायामुद्धवार्चने अस्थिराया विकल्प स्यात् सण्डिले तु भवेद्वयम् सपनं त्वविलेप्यायाम् अन्यत्र परिमार्जनं द्रव्यैः प्रसिद्धैरद्यागः प्रविवादिषु अमायिनः भक्तस्य च यथा लब्धैः हृदि भावेन चैव हि स्नानालङ्करणं प्रेष्टम् अर्चायामेव तूद्धव सण्डिले तत्त्वविन्यासः बह्नावाज्यप्लुतं हविः सूर्ये चाभ्यर्हणं पृष्टं सलिले सलिलादिभिः श्रद्धया उपाहृतं प्रेष्टं भक्तेन मम वार्यपे भूर्यपि अवक्तोपहृतं नमे तोषाय कल्पते गन्धः धूपः सुमनसः दीपः नाद्यं च किं पुनः शुचिः संवृत संभारः प्राग्दर्भैः कल्पितासनः आसीनः प्रागुदक्वार्चेत अर्चायामत सम्मुखः कृतन्यासः मदर्चा पाडिना व्रजेत् कलशं प्रोक्षणीयं च यतावत् उपसाधयेत् तदद्भिः देवयजनं द्रव्याणि आत्मानमेव च
प्रोक्ष्य पात्राणि त्रीनद्भिः तैस्ते द्रव्यैश्च साधयेत् पाद्य अर्घ्याचमनीयार्थम् त्रीणि पात्राणि दैशिकः हृदा शीर्ष्यात् शिखया गायत्र्या च अभिमन्त्रयेत् पिण्डे वायु अग्नि संशुद्धे हृत्पद्मस्थां परां मम अन्वीं जीवकलां ध्यायेत् नारान्ते सिद्धभाविताया तया आत्मभूतया पिण्डे व्याप्ते सम्पूज्य तन्मयः आवाह्यार्चादिषु स्थाप्य यस्ताङ्गं मां प्रपूजयेत् पाद्य उपस्पर्शनार्हणादीन् उपचारान् प्रकल्पयेत् धर्मादिभिश्च नवभिः कल्पयित्वा आसनं मम पद्ममष्टदलं तत्र कर्णिका केसरोज्ज्वलौ उभाभ्यां वेदतन्त्राभ्यां मह्यं तु भयसिद्धये सुदर्शनं पाञ्चजन्यं गदातीषु धनुर्हलाने मुसलं कौस्तुभं माला श्रीवत्सं चानुपूजयेत् नन्दं सुनन्दं गरुडं प्रचण्डं चण्डमेव च महाबलं बलं चेव कुमुदं कुमुदे क्षणं दुर्गा विनायकं व्यासं निष्पत्सेनं गुरुन् सुराने स्वे स्वे स्थाने तु अभिमुखान् पूजयेत् प्रोक्षणादिभिः चन्दनो क्षीरकर्पूर कुङ्कुमा गुरुवासिते सलिलैः स्थापयेत् मन्त्रैः इत्यदा विभवे सति स्वर्णकर्मानुवाक्येन महापुरुषविद्यया पौरुषेणापि सूक्तेन सामभिराजनादिभिः वस्त्र उपवीत आभरण पत्र स्रग्गन्धलेपनैः अलङ्कुर्वीत सप्रेम मद्भक्तः मां यथोचितं पाद्यम् आचमनीयं च गन्धं सुमनसः अक्षतान् धूपदीप उपहाराणि दद्यान् मे श्रद्धयार्चकः गुडपायस सर्पीषि शष्कुल्या पूपमोदकान् संयावदधिसूपांश्च नैवेद्यं सति कल्पयेत् अभ्यङ्ग उन्मर्दनादर्श दन्तदावाभिषेचनम् अन्नादि अगीत नृत्यानि पर्वणि स्युः अतान्वहं विधिना विहिते कुण्डे मेखला गर्दवेदिभिः अग्निबाधाय परितः समूहे पाणिनोदितं परिस्तीर्यात परियुक्षेदन्वाधाय यथा विधि प्रोक्षण्यासाद्य द्रव्याणि प्रोक्ष्याग्न्यौ भावयेतमा तप्तजाम्बूनदः प्रख्यं शङ्ख चक्र गदा भुजैः लसच्चतुर्भुजं शान्तं पद्मकिञ्जल्कवाससं पुरकिरीटकटक कटिसूत्रवराङ्गदम् श्रीवत्सवक्षसम्भ्राजत् कौस्तुभं वनमालिनं ध्यायन्नभ्यच्चदारूढि हविषाभिगृह्णाति च प्रात्याज्य भागावाघारो प्रास्याज्य भागो आधारो प्रास्याज्य भागो आघारो दत्वा च प्लप्लुतं हविः
जुहुयान्मूलमन्त्रेण षोडशार्चावदानतः धर्मादिभ्यो यथा न्यायं मन्त्रैः स्पृष्टकृतं बुधः व्यख्यात नमस्कृत्य पार्षदेभ्यो बलिं हरेत् मूलमन्त्रं जपेत् ब्रह्म स्मरन्नारायणात्मकं दत्त्वा आचमनमुच्छेषं विश्वक्सेनाय कल्पयेत् मुखवासं सुरभिमत् ताम्बूलाद्यमधार्हयेत् उपगायन् गृणन् नृत्यन् कर्माणि अभिनयन् मम मत्कथाः श्रावयन् शृण्वन् मुहूर्तं क्षणिको भवेत् तवैः उच्चावचैः स्तोत्रैः पौराणैः प्राकृतैरपि स्तुत्वा प्रसीद भगवन् इति वन्देत दण्डवत् शिरोमत्पादयो कृत्वा बाहुभ्यां च परस्परं प्रपल्लं पाहि माम् ईशा भीतं मृत्युग्रहार्णवात् इति शेषा मया दत्तां शिरस्य आदाय सादरम् उद्वासये चेदुद्वास्यं ज्योतिः ज्योतिषि तत्पुनः अर्चादिषु यदा यत्र श्रद्धा वा तत्र च अर्चयेत् सर्वभूतेषु आत्मानि च सर्वात्माहं अवस्थितः एवं क्रियायोगपतैः पुमान् वैदिकतान्त्रिकैः अर्चयन्नुभयतः सिद्धिं मत्तो विन्दन्ति अभीप्सिताः मदर्चां सम्प्रतिष्ठाप्य मन्दिरं कारये दृढं पुष्प उद्यानानि रम्यानि पूजायात्र उत्सवाश्रितान् पूजादीना प्रवाहार्थं महापर्वत्पथान्वहम् क्षेत्रापनपुरग्रामान् दत्त्वा मत्सार्ष्टिदामियात् प्रतिष्ठया सार्वभौमं सद्मना भुवनत्रयं पूजादिना ब्रह्मलोकं त्रिबिल्मत्साम्यतामियात् मामेव नैरपेक्ष्येन भक्तियोगेन विन्दति भक्तियोगं स लभते एवं यः पूजयेत माया यस्त्वदत्तां परैर्दत्तां हरेत सुरविप्रयोः वृत्तिं स जायते विद्भुग वर्षाणाम् अयुतायुतं कर्तुश्च सारथेर्हेतोः अनुमोदितुरेव च कर्मणा भागिनः प्रेत्य भूयो भूयसि तत्फलम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 27 श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।